कदाचित् कालिन्दी तटविपिन सङ्गीतकरवो मुदा गोपी नारी वदन कमलास्वादमधुपः रमा शम्भु ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथस्वामी नयनपथगामी भवतु मे। भुजे सव्वे वेणुं शिरसि शिखिपिञ्छङ्कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथस्वामी नयनपथगामी भवतु मे। महाम्भोदे स्थिरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तः सहजबलभद्रेण बलिना सुभद्रा मध्यस्थः सकलसुर।